एक शृङ्गालः एक शृङ्गाल एक शृङ्गाल वनं गच्छति स वनं गच्छति एक शृङ्गाल वनं गच्छति स वनं गच्छति पिपासा तस्य बुभुक्षा पिपासा तस्य बुभुक्षा पिपासा बुभुक्षा धनं गच्छति स वनं गच्छति किं च करोति सः किं च करोति सः किं च करोति वामत् पश्यति दक्षिणतः पश्यति वामत् पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति स्वेदः जायते तृषा जायते इति गच्छति किं न लभ्यते इति गच्छति किमपि न लभ्यते तत्र गच्छति किमपि लभते किमपि न लभते श्रान्ता जायते खिन्ना जायते किं च पश्यति सः किं च पश्यति किं च पश्यति सः किं च पश्यति पश्यति द्राक्षालताम् पश्यति द्राक्षालताम् स पश्यति द्राक्षालताम् उपरि उपरि लतासु दृश्यते च ततः फलम् दृश्यते च ततः फलम् अनुसरण तन्मुखे रस जायते अनुक्षणं तन्मुखे सरस जायते किं च करोति सः किं च करोति एकवार उत्पत्ति द्विवार उत्पत्ति त्रिवारम् उत्पत्ति पुनः पुनः उत्पत्ति स्वेदः जायते श्रमः जायते लभते न द्राक्षफलं लभते न द्राक्षफलं किं च कष्यति किं च कष्यति आम्रं द्राक्षफलम् इत्यमेव कथयति पलायते इत्यमेव कथयति